अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च भूकम्पाघातः। गृहेभ्यः बहिः आगताः आसन् जनाः। प्रातः 5:30 पश्चात् अनुभूतं कम्पनम्। आधिकारिकसूचनानुसारं 4 मिता अंकिता भूकम्पस्य तीव्रता। प्रधानमन्त्रिणः अध्यक्षतायाम् अद्य भवेत् मुख्यनिर्वाचनायुक्तस्य नियुक्तये चयनसमितेः उपवेशनम्। विधिमन्त्री अथ नेतृप्रतिपक्षः अपि उपवेशने सम्मिलितो भवेताम्। शीर्षन्यायालये अद्य उपासनास्थलविषयकेन विधेयकेन सम्बद्धासु याचिकासु भवेत् वादश्रवणम्। यस्य कस्यापि पूजास्थलस्य धार्मिकस्वरूपपरिवर्तने प्रतिबन्धं स्थापयति प्रवर्तमानः विधिः। नवदिल्लीतः प्रयागराजं यावत् गम्यमानानां पञ्चसङ्ख्याकानां विशेष रेलयानानां विहितमस्ति प्रबन्धनम्। स्थानकस्य 16 संख्याकमार्गीयसरणितः गच्छेयुः एतानि रेलयानानि। यात्रिभ्यः 139 इत्यत्र प्रकल्पिताः सन्ति साहाय्यसौविध्यम्। अथ मार्च मासस्य 22 दिनाङ्कतः समारभेत IPL इत्येतस्य 18 संस्करणम्। गतविजेतुः KKR इत्येतस्य दलस्य अथ RCB इत्येतस्य दलस्य च मध्ये क्रीडिता स्यात्। प्रतियोगितायाः एतस्याः प्रथमा स्पर्धा मे मासस्य 25 दिनाङ्के कोलकातानगरे स्यात् निर्णायिका स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। दिल्ल्यां राष्ट्रिय राजधानी क्षेत्रे च अनतिचिरमेव भूकम्पाघातः जातः। प्रातःकाले भूकम्पनम् अनुभूय जनाः गृहेभ्यः बहिः आगताः आसन्। प्रातः 5:30 पश्चात् जनाः कम्पनम् एतत् अनुभूतवन्तः। तावत् आधिकारिकसूचनानुसारं भूकम्पस्य तीव्रता 4 मिता अंकिता। नवदिल्लीस्थे मेजर ध्यानचंद क्रीडाङ्गणे समायोज्यमानस्य आदिमहोत्सवस्य एतस्य समुद्घाटनं तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कृतवती। ऐषमः महोत्सवे एतस्मिन् प्रायः 250 संख्याकानाम् आपणानां व्यवस्थापनं दृश्यते। अत्र आदिमहोत्सवे श्रीलङ्का इण्डोनेशिया इत्येतयोः देशयोः अपि आदिवासीसमुदायस्य जनाः सम्मिलिताः सन्ति इति ध्यातव्यम्। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्लीस्थे भारतमण्डपे भारत टेक्स एक्सपो इत्याख्य प्रदर्शनीं समुद्घाटितवान्। अत्र 20 देशाः सहभागं कुर्वन्ति। तेन तावत् वस्त्रोद्योगसंवर्धनाय अत्र उपस्थितः भूत्वा मन्त्रविशेषः अपि ख्यापितः। प्रधानमन्त्री नरेन्द्र मोदी सदैव संस्कृतं भारतविद्यां वा प्रशंसति। सहैव एतत् सम्बद्धान् जनान् च सम्मानयति अपि। तावदेतस्मिन्नेव क्रमे विश्वप्रसिद्धस्य वैदिकविदुषः टोनी नादर इत्यस्य असौ प्रशंसनमकरोत्। भारतीयां संस्कृतिम् अथ आध्यात्मिकतां प्रति तदीयां श्रद्धां गूढज्ञानान्वयितां च असौ सविशेषम् उपन्यस्य। प्रधानमन्त्री तावत् मोदी एक्स इति सामाजिकान्तर्जालपटले लिखितवान्। कतिपयदिनपूर्वं मदीयः संवादः डॉक्टर टोनी नादर इत्येतेन सह जातः। भारतीयां संस्कृतिम् अथ आध्यात्मिकतां प्रति तदीयं ज्ञानम् उत्साहान्वयनं च प्रशंसार्हम्। न्यूरोसैन्स् नाम स्नायुविज्ञानम् इत्येतस्मिन् विषये लब्धशोधोपाधिकः अथ हार्वर्ड विश्वविद्यालयतः अथ मैसाचुसेट्स् इन्स्टिट्यूट ऑफ टेक्नोलॉजी इत्यतः अपि प्राप्तप्रशिक्षणः डॉक्टर टोनी इत्यसौ अनतिचिरमेव प्रधानमन्त्रिणं मोदिनं मेलितुं नवदिल्लीमागतः आसीत्। प्रधानमन्त्रिणः दूरदर्शने अथ उत्साहवर्धकनेतृत्वार्थमसौ तस्य प्रशंसां विहितवान्। नादर इत्यसौ अपि संसूचितवान् यत् माननीय प्रधानमन्त्रिणा मोदीवर्येण सह तदीये आवासे आवयोः उत्तमम् आत्मीयं च मेलनम् अभवत्, यत्र आवाभ्यां वेदमहर्षिभावातीतध्यानचेतना विज्ञानादिविषयेषु चर्चा विहिता। एतादृशस्य नेतुः बुद्धिमत्त्वस्य ज्ञानस्य च प्रत्यक्षरूपेण दर्शनं वास्तविकतया प्रेरणाप्रदमासीत्। यः प्रधानमन्त्री न केवलं भारतम् अपितु सम्पूर्णं विश्वं कुटुम्बत्वेन समर्थयति
इति अवधेयं यत् भावातीत ध्यानगुरुः महर्षि महेश योगिनः उत्तराधिकारित्वेन नादर् इत्यसौ शताधिकेषु देशेषु अन्ताराष्ट्रियसङ्घटनानां प्रमुखः अस्ति। मुख्य निर्वाचनायुक्तस्य राजीव कुमारस्य कार्यकालः प्रवर्तमानमासस्य अर्थात् फेब्रुवरी मासस्य 18 दिनाङ्के समाप्तः भवेत्। नूतनस्य मुख्य निर्वाचनायुक्तस्य चयनार्थं प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां चयनसमितेः उपवेशनम् अद्य भवेत्। उपवेशने एतस्मिन् विधिमन्त्रिणं समेत्य नेतृप्रतिपक्षः च सम्मिलितो भवेताम्। समितेः परामर्शानुगुणं राष्ट्रपतिः तावत् अग्रिमस्य मुख्य निर्वाचनायुक्तस्य नियुक्तिं कुर्यात्। नवदिल्लीस्थ रेलस्थानके जातायाः जनसम्मर्दसम्भ्रमस्थितेः कारणान्वीक्षणं जायमानमस्ति, यदर्थं द्विसदस्यीया उच्चसमितिः एतत् प्रकरणं तावत् सङ्घटितमस्ति। समितिः एषा स्थानकसम्बद्धानि सर्वाणि दृश्याङ्कनानि संवीक्षते। ध्यातव्यमस्ति यत् नवदिल्लीस्थ रेलस्थानके जातया जनसम्मर्दसम्भ्रमस्थित्या 18 जनानां मृत्युः अभवत् अथ 13 जनाः आहताः इत्यपि तावत् सूच्यते। तावत् नवदिल्लीस्थ रेलस्थानकं सुरक्षादिदृष्ट्या सर्वतः नियन्त्रणे अस्ति अथ तत्रत्या स्थितिः सामान्या अपि जाता। यातायातव्यवस्था तावत् सम्यक् स्थित्यां दरीदृश्यते। अधुना च वार्ता वाराणस्यां समारब्धस्य काशी तमिल संगमम् इत्येतस्य तृतीयसंस्करणस्य। धर्म संस्कृत्योः प्राचीनतमयोः स्थलयोः वाराणसी तमिलनाडु इत्येतयोः समागमोत्सवस्य अर्थात् काशी तमिल संगमम् इत्यस्य आयोजनं वाराणस्यां जायमानम्। वाराणस्याम् एतस्मिन् 10 दिवसीये कार्यक्रमे विभिन्नेभ्यः क्षेत्रेभ्यः सम्बद्धाः प्रायः 1200 प्रतिनिधयः तमिलनाडुराज्यतः अत्र सहभागं कुर्वन्ति। प्राचीनभारते शिक्षा संस्कृत्योः महत्त्वपूर्णकेन्द्रयोः वाराणसी तमिलनाडु इत्येतयोः मिथः सांस्कृतिकसम्बन्धानां पुनरुज्जीवनार्थं काशी तमिल संगमस्य आयोजनं क्रियमाणमस्ति। काशी तमिल संगमस्य उद्देश्यम् एकतायां विविधतायाः दृढीकरणम्। विशेषरूपेण काशी तमिलनाडु इत्येतयोः परस्परं सम्बन्धदृढीकरणमपि अनेन अभीष्टम्। अत्रावसरे केन्द्रीयमन्त्री धर्मेन्द्रप्रधानः काशी तमिल संगमम् इति कार्यक्रमम् एकं भारतं श्रेष्ठं भारतम् इत्यस्य सर्वतः बृहत् प्रमाणत्वेन संसूचितवान्। तावत् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः एतस्मिन् अवसरे उक्तवान् यत् विश्वस्य सर्वतः बृहद् आध्यात्मिकम् अथ सांस्कृतिकं महाकुम्भरूपम् आयोजनं प्रयागराजे प्रवर्तमानमस्ति। अनेन सहैव काशी तमिल संगमम् इत्यस्य आयोजनं सौभाग्यविषयः अस्ति इति। जहां जाति का भेद नहीं, पाति का भेद नहीं, क्षेत्र का भेद नहीं, एक भारत श्रेष्ठ भारत की परिकल्पना को लेकर के हर हर गंगे का उद्घोष करते हुए, मां गंगा का आशीर्वाद लेते हुए हर श्रद्धालु देश के अलग अलग कोने से आकर के आस्था की डुबकी लगा रहा है। इससे बड़ा आयोजन दुनिया के अंदर कहीं नहीं हुआ है। यह अब तक का सबसे बड़ा आयोजन है जो 51 करोड़ श्रद्धालुओं को अब तक अपने साथ जोड़ चुका है। और मुझे प्रसन्नता है कि इस बार महाकुंभ के इस आयोजन के साथ काशी तमिल संगमम को भी जोड़ने का अवसर प्राप्त हो रहा है। इसलिए मैं अंतःकरण से आप सबका हृदय से अभिनंदन करता हूं, स्वागत करता हूं। केन्द्रीय सूचना प्रसारण राज्यमंत्री डॉक्टर एल मुरुगन इत्यसौ तावत् काशी तमिल संगम समायोजने उक्तवान् यत् काशी तमिल वर्ति सम्बन्धाः न्यूनातिन्यूनं 10,000 वर्ष प्राक्तनाः सन्ति इति। एक भारत श्रेष्ठ भारत के अंतर्गत हमारा प्रधानमंत्री श्री नरेंद्र मोदी जी का एक बहुत बड़ा विजन है, ये काशी तमिल संगम करने के लिए। वो काशी में काशी तमिल का एक बहुत बड़ा संबंध है। इस संबंध आज नहीं कल नहीं, वो 5,000 का साल का पहले के संबंध है।
एकषष्टितमं म्यूनिक् सुरक्षा सम्मेलनं फेब्रुवरी मासस्य 14 दिनाङ्कतः 16 दिनाङ्कं यावत् समायोजितम् अभवत्। ध्यातव्यमस्ति यत् विदेशमन्त्री डॉक्टर एस् जयशङ्करः एतस्मिन् म्यूनिक् सुरक्षा सम्मेलने सहभागं कृतवान्। सम्मेलनम् अतिरिच्य विदेशमन्त्री ऑस्ट्रिया, रोमानिया, डेन्मार्क, मंगोलिया, अर्जेंटीना इत्येतेषु देशेषु स्वसमकक्षैः सह मेलनं कृतवान्। मेलनावधौ असौ व्यापारे परस्परं सहयोगे सुरक्षा संरचनायां च समागम्यमानेषु समाह्वानेषु अपि चर्चां विहितवान्। अत्र तावत् विदेशमन्त्री डॉक्टर एस् जयशङ्करः पश्चिमवर्तिदेशान् लोकतन्त्रपरं बिम्बं दर्शितवान्। असौ उक्तवान् यत् भारते यथासमयं लोकतन्त्रम् इतोपि उज्जीवितं जायते। जयशङ्करः जर्मनीदेशस्य म्यूनिक् इत्यत्र आयोजिते सुरक्षासम्मेलने एतत् सर्वमपि प्रतिपादितवान्। असौ मतदानावधौ अङ्गुल्यां संसृष्टां मशीं प्रदर्शयन् तत्र अवोचत् यत् अस्मभ्यं लोकतन्त्रं केवलं सिद्धान्तमात्रं नास्ति, अपि तु परिणतिं प्रति नीतं प्रतिज्ञावचनमस्ति इति। संकटापन्नं लोकतन्त्रम् इत्थं कथ्यमानान् पश्चिमवर्तिदेशान् आलक्ष्य बांग्लादेशस्य नामोच्चारणं विना एव असौ कटाक्षमकरोत्। विदेशमन्त्री उक्तवान् यत् पश्चिमवर्तिभिः देशैः वैश्विकस्तरे लोकतान्त्रिकेतराः नीतयः प्रोत्साहिताः सन्ति। ते सर्वे अवशिष्टभागेषु स्वकीयस्य लोकतन्त्रस्य प्रारूपप्रवर्तनाय सबलं यतन्ते। पश्चिमवर्तिभिः देशैः अपि तावत् वस्तुतः पश्चिमेतरदेशानां सफलप्रारूपाणि ग्राह्याणि अनुसर्तव्यानि च। जयशङ्करेण उक्तं भारतेन स्वातन्त्र्योत्तरं लोकतन्त्रम् एतदर्थम् अङ्गीकृतं यतोहि एतत् अस्माकं परामर्शसंस्कृत्या अथ वैविध्ययुतसमाजस्य मूल्यैः सह साम्यं सन्धत्ते इति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।